विष्णुर्महेश्वर लोककर्ता जगन्नाथो महाकर्ता महायशाः महर्षि कपिलाचार्यो लोकचारी सुरहरे जीवपाणश्च सुरः संसारपालकः एको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहु शतबाहु सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भ परुहरे पद्महस्तो देवपालो दैत्यारिर्दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहु चतुराननसेवितः पद्महस्तश्चक्रपाणि शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथ प्रीतिदश्च सर्वदेवप्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुप्तगङ्गोपलब्धिश्च तुलसीप्रीतिवर्धनः जगदीश श्रीनिवासः श्रीपति श्रीगदाग्रजः सरस्वती मूलाधारः श्रीवत्स श्रीदयानिधि प्रजापति भृगुपति भार्गवो नीलसुन्दरः जोगमाया गुणारूपो जगज्जोनाश्वरो हरिः आदित्यः प्रलयोद्धारी आदौ संसारपालकः कृपाविष्टः पद्मपाणि प्रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकरः जगद्व्यापी श्रीकरः शङ्खशोभितः